अद्यः पाठः अद्य यः पाठः सः यतो हि अस्माभिः प्रत्याहारः कथं निर्मीयते इत्संज्ञकवर्णः कथम् इत्संज्ञा कथं भवति इति अग्रे विषयः वर्तते। इतः पूर्वम् अस्माभिः आलोचितं पूर्वसूत्रं प्रत्याहारनिर्माणस्य आसीत् आदिरन्तेन सहिता। तत्र गतः विषयः आदिः यस्मात् पूर्वं भवति परं नास्ति स आदिः एवञ्च यस्मात् यस्मात् पूर्वं नास्ति परमस्ति सः आदिः यस्मात् पूर्वम् अस्ति परं नास्ति सः अन्त्यः इति एवं रूपेण शब्दानाम् अर्थः भवन्ति आदिः अन्तेन हिता सह द्वयोः आदिना आदेः अन्त्यस्य च उच्चारणं कृतं चेत् आद्यन्तयोः मध्ये ये भवन्ति तेषामपि ग्रहणं भवति। आद्यस्यापि ग्रहणम् आवश्यकम् अन्त्यस्यापि ग्रहणम् आवश्यकम्। अन्त्यस्य ग्रहणं कुतः न भवति चेत् अन्त्यः इत्संज्ञकः तस्य ग्रहणं न कर्तव्यम् इति उक्तमस्ति। तस्मात् ग्रहणं न भवति अथवा अन्यथा अन्त्यस्यापि भवेत्। येन नियमेन आदेः भवति तेन नियमेन अन्त्यस्यापि, परन्तु तन्न भवति यतोहि सः इत्संज्ञकः भवति अस्ति। एवञ्च सूत्रे उक्तमस्ति आदिः संज्ञा भवति न वा। आदिः अन्त्येन इता सह वर्तते चेत् संज्ञा भवति इति एवं रूपेण तस्य सूत्रस्य अर्थः अस्माभिः कृतः। माहेश्वरसूत्रेषु तस्य उपयोगः अपि कृतः। काश्चन संज्ञाः तत्र तत्र निर्मिताः च। अधुना किञ्चित् अस्य दर्शनं कर्तव्यम्। शेर् सर्वात् इदं दर्शयामि दर्शयितुम् इच्छामि। अत्र अत्र इदम् अष्टाध्यायी.com इति एकं वेब्सैट् अस्ति। ऐप् अपि भवति तेषां कृते। तत्र यदि यथा अष्टाध्याय्याः सूत्रपाठः भवति किल, अष्टाध्याय्यां सूत्रपाठः भवति कथमस्ति सः। वृद्धिरादैः अदेङ् गुणः एको गुणवृद्धि न धातु लोप आर्त धातु के किम् इति च दीधि वे वीटाम् अलोनन्तराः संयोगः इति एवं रूपेण अनेन क्रमेण पाणिनिना सूत्राणि लिखितानि सन्ति। तत्र इयं या वामे संख्या वर्तते सा प्रथम संख्या अध्यायं दर्शयति, द्वितीय संख्या पादं दर्शयति, तृतीय संख्या सूत्रस्य क्रमं दर्शयति। प्रथमं सूत्रं, द्वितीयं सूत्रं, तृतीयं सूत्रम् इति। वैयाकरण सिद्धांत कौमुदी इति ग्रन्थः अस्ति। तत्रापि सूत्राणि भिन्नक्रमेण सन्ति। तस्मात् अत्र कौमुद्यां कुत्र इदं सूत्रमस्ति इति अत्र लिखितमस्ति। परन्तु सम्प्रति यद् आयोजनं तत्तु अष्टाध्यायी क्रमेण पाणिनिना येन क्रमेण लिखितं तथा आयोजनमस्ति। अत्र अस्माभिः यत् स्थलं द्रष्टव्यमस्ति तत् प्रथमाध्यायस्य तृतीयपादस्य प्रथमसूत्रात् आरभ्य अग्रे द्रष्टव्यमस्ति। तत्र तावत् इच्छामि। साक्षात् अष्टाध्याय्यां किं लिखितमस्ति इति पश्यामः। अत्र अयं द्वितीयपादः समाप्तः। ततः परमेण अत्र तृतीयः पादः आरब्धः। तृतीयपादस्य प्रथमं सूत्रं भूवादयो धातवः। ततः परमस्ति उपदेशे जनुनासिक हलन्त्यं न विभक्तौ स्माः आदिर्नीकुरवः शः प्रत्ययस्य चुटु लशक्वतन्तिते तस्य लोपः इति एतावत्पर्यन्तम् अस्माभिः बोद्धव्यमस्ति। अत्र इत्संज्ञा केषां भवति केषां न भवति इति विषये उक्तमस्ति।
अत्र सामान्यतः पश्यामः चेत् लघुभूतं सूत्रमस्ति। अत्यल्पानि पदानि प्रत्येकं सूत्रेषु वर्तन्ते, क्वचित् तु एकं पदं पदद्वयम् इति एवं दृश्यते। अधुना अस्य एतेषां सूत्राणाम् अर्थः कथं भवति इति आलोचना कर्तव्या अस्ति। तत्र अधुना वयं ईषत् परिवर्तनम् अत्र अस्ति। अत्र अधुना मया तानि एव सूत्राणि अत्र आनीय लिखितानि सन्ति। तत्र उपदेशे जनुनासिकै थलन्त्यं न विभक्तौ तु स्मः आदिर्येटुडाभाष प्रत्ययस्य चुटु लशक होतत्ति तस्य लोपः इति एतानि सूत्राणि येन क्रमेण पाणिनिमुनिना लिखितानि तेनैव क्रमेण अत्र आनीय स्थापितानि। अत्र अर्थकरणार्थं किं कर्तव्यम् इति चेत् यद् अस्माभिः किञ्चित् किञ्चित् आलोचितं सर्वप्रथमं पदच्छेदः। तर्हि अत्र यथा उपयोगाय भवेत् तथा पदच्छेदः कृतः। अत्र पश्यत, उपदेशे अच् अनुनासिकः इत्, उपदेशे अच् अनुनासिकः इति एवं पदच्छेदः जातः। अत्र अच् इति किम् इति चेत् अस्माभिः प्रत्याहारः निर्मितः। तत्र अच् इत्यनेन सर्वे स्वराः बोध्यन्ते। अच् इति संज्ञा अस्ति इति अस्माभिः आदिरन्तेन सहेता इति सूत्रालोचनकाले उदाहरणत्वेन आलोचितम्। अच् इति सर्वे स्वराः। तर्हि अच् यदि अनुनासिकः अस्ति तर्हि तस्य इत् इति संज्ञा भवति। संज्ञा भवति इति संज्ञा इति अध्याहारः कर्तव्यः स्यात्। इत् इति अस्ति, इत् इति संज्ञा भवति। कुत्र विद्यमानः अच् अनुनासिकः अच् इत् संज्ञकः भवति इति चेत् उपदेशे। यदि क्वचित् उपदेशः अस्ति, उपदेशे यदि अच् वर्तते स च अच् यदि अनुनासिकः अस्ति तर्हि तस्य इत् इति संज्ञा भवति। इत् संज्ञा भवति चेत् किं कर्तव्यं स विचारः परं करिष्यते। अधुना केवलं इत् संज्ञा भवति, संज्ञाकरणम् अस्ति। तर्हि अत्र प्रश्नः उदेति, कः इत्, कः उपदेशः। उपदेशः आद्योच्चारणम् इति लघुसिद्धान्तकौमुद्यां लिखितमस्ति। आद्यञ्च तदुच्चारणम् आद्योच्चारणम् अथवा आद्यानाम् उच्चारणम् आद्योच्चारणम् इति विविधाः विग्रहाः तस्य समासस्य प्रदर्शन्ते। तत्र इदं बोद्धव्यम्। एकः श्लोकः वर्तते, धातुसूत्र गणोनादि वाक्य लिंगानुशासनम आगम प्रत्ययादेशाः प्रत्ययादेशा उपदेशाः प्रकीर्तिताः इति एकः श्लोकः अस्ति। धातुसूत्र गणोनादि वाक्य लिंगानुशासनम आगम प्रत्ययादेशाः उपदेशाः प्रकीर्तिताः। अत्र साक्षात् के उपदेशः इत्येव उक्तम्, परिगणनं कृतम्। किमस्ति अत्र परिगणनं, परिगणनम् अथवा व्यवसायः। परिगणनम् एव व्यवसायः, साक्षात् व्यवसायः कृतः। अर्थात् किञ्चित् बोद्धव्यं, कोऽपि अर्थः बोद्धव्यः चेत् लक्षणं वा क्रियतां साक्षात् परिगणनं वा क्रियताम्। विविधाः पन्थाः सन्ति। तस् लक्षणं भवति, परिगणनं भवति, परिगणनं लक्षणं च इत्यपि भवति। परिगणितभिन्नाः
तत्र लक्षणं भवति अथवा एवं रूपेण विविधाः प्रकाराः तत्र बोधनार्थं क्रियन्ते। सर्वेपि व्याकरणे प्रायः अवलम्ब्यन्ते। अत्र केवलं परिगणनम् आचार्यैः कैश्चित् कृतमस्ति। धातुसूत्रगणोनादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशः उपदेशाः प्रकीर्तिताः। के उपदेशाः तर्हि? पाणिनिमुनिना धातुपाठः लिखितः। धातुपाठे ये धातवः लिखिताः सन्ति तत्र यदि अयं धातुपाठः भवति उपदेशः तर्हि पाणिनिना लिखितः धातुः उपदेशः। तत्र यदि कश्चित् अच् वर्णः अस्ति स यदि अनुनासिकः अस्ति तर्हि तस्य इत् संज्ञा कर्तव्या। एवं पाणिनिना सूत्रपाठः लिखितः, सूत्राणि लिखितानि। सूत्रे यदि क्वचित् अनुनासिकः अच् अस्ति तर्हि तस्य इत् संज्ञा। एवं उणादि सूत्राणि सन्ति। प्रायः सार्धसप्तशतं सूत्राणि सन्ति उनादि, यानि सूत्रपाठे न भवन्ति। सूत्रपाठात् बहिः अष्टाध्याय्याः बहिर्भवन्ति उणादिसूत्राणि। तत्रापि एवमेव अयं नियमः वर्तते। तत्र यदि कश्चित् अच् अस्ति स यदि अनुनासिकः स्यात् तर्हि तस्य इत् संज्ञा। वाक्यं किम् इति चेत् वाक्यकारः वररुचिः। वाक्यकारः वररुचिः। वररुचिना यानि वाक्यानि अर्थात् वार्तिकानि रचितानि तत्र यदि कश्चित् अच् वर्णः अस्ति सः यदि अनुनासिकः तर्हि सः अपि इत्। तस्मात् अत्र किं किम् आयाति? उपदेशः इत्युक्ते किं? धातुपाठः, सूत्रपाठः, गणपाठः। पाणिनिमुनिना गणपाठोऽपि लिखितः वर्तते। तत्रापि यदि एवम् अनुनासिकः अच् अस्ति चेत् इत्संज्ञकः भवति। उणादिसूत्राणि, वार्तिकानि, लिङ्गानुशासनं। पाणिनिमुनिना लिङ्गानुशासनं, नाम लिङ्गानुशासनम् इत्यपि ग्रन्थः लिखितः अस्ति। तत्रापि अयमेव नियमः यत् अनुनासिकः अच् अस्ति चेत् इत्संज्ञा। एवं आगमः प्रत्ययः आदेशः। आगम प्रत्ययादेशः पाणिनिमुनिः सूत्र लक्ष्यस्य संस्कारार्थं क्वचित् आगमं करोति, क्वचित् प्रत्ययं योजयति, क्वचित् आदेशं करोति। तत्र अग्रे क्रमशः एतद्विषये किञ्चित् स्पष्टता भवेत्। तथापि अत्र आगमः इत्युक्ते कश्चित् वर्णः, वर्णसमुदायः वा आनीय कुत्रचित् योज्यते, न कस्यापि अपसारणं क्रियते, तदा आगमः इति भवति। प्रत्ययः तत्र पाणिनिमुनिना तृतीयाध्याये प्रत्ययः परश्च इति अधिकारः कृतः। तृतीय चतुर्थ पंचमाध्याये ये विधीयन्ते ते प्रत्ययाः इति अत्र सामान्यतः उच्यते। आदेशः कः इति चेत् आदेशः तथा वर्णः, वर्णसमुदायो वा यः आनीय योज्यते परन्तु कस्यचित् अपसारणं करोति। अर्थात् एकम् आसनमस्ति, तस्मिन् आसने कश्चित् उपविष्टः, अपरः जनः आगतः, येनम् अपसारयति तत्र उपविशति, सः भवति आदेशः। आगमः कः इति चेत् यः आसने उपविष्टः वर्तते स तु अस्ति एव, तस्मिन्नेव आसने किञ्चित् स्थानं कृत्वा उपविशति, सोऽपि वर्तते अयमपि वर्तते इति। आगमः मित्रवत् भवति, आदेशः शत्रुवत् भवति इति प्रचारः भवति। तर्हि धातुसूत्रगणोनादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेश उपदेशाः प्रकीर्तिताः इति उपदेशविषये ज्ञायते। तर्हि किम् उपदेशः यदि क्वचिदस्ति तत्र यदि अनुनासिकः अच् अस्ति तर्हि तस्य इत्संज्ञा भवति। एकम् उदाहरणं स्वीकुर्मः। हयवरट् लण् इति। लण् इत्यत्र यदि स्मर्यते, लण् मध्ये तु इत्संज्ञकः। हकारादिषु अकारः उच्चारणार्थः, लण् मध्ये तु इत्संज्ञकः। लण् इति अयं यः प्रत्याहारः वर्तते तत्र ल ततः परम् अ इति वर्णः वर्तते। तत्र इदानीं बिन्दुलेखनं सम्भवेन्न वा इति तट्टङ्कनं कठिनमस्ति। तर्हि उपरि चन्द्रः बिन्दुश्च, चन्द्रबिन्दुः इति लिखितः अस्ति चेत् तत्र केवलम् अनुसारं वा लिखामि तदपि न गृह्णाति। किमिदं चित्रं भोः? भवतु अनुस्वारः। हा, आगतम्। तर्हि अत्र लण् इति सूत्रे इदं इदं सूत्रं किल धातुसूत्र। इदं सूत्रमस्ति, माहेश्वरसूत्रं, न पाणिनिसूत्रम्।
तर्हि इदं यत् सूत्रं वर्तते अत्र अच् अस्ति स च अच् अनुनासिकः अस्ति, तस्मात् तस्य इत् संज्ञा भवेत्। अस्य अकारस्य इत् संज्ञा भवेत्। लण् मध्ये तु इत् संज्ञकः इति अस्ति, तस्मात् इदमत्र बोद्धव्यम्। एकम् उदाहरणम् अस्माभिः दृष्टम्। एवम् अग्रे सरामः। बहूनि उदाहरणानि भविष्यन्ति, तस्मात् चिन्ता नास्ति। उपदेशे जनुनासिक इत्यनेन इत्यस्य उदाहरणस्थलानि अत्यन्तानि भवन्ति अग्रे, तस्मात् तत् अधुना तत्र तथा चिन्ता न कर्तव्या। ततः परं सूत्रमस्ति हलन्त्यं, वयम् अत्र पश्यामः। द्वितीयं सूत्रं हलन्त्यं, प्रथमं तु गतम्। इत् संज्ञा भवति। अधुना हलन्त्यम् इत्यत्र पदच्छेदः हल् अन्त्यम्। अन्त्यं हल्, हल् इति वस्तुतः प्रत्याहारः, तेन वर्णः बोध्यते। तर्हि अन्त्यः हल् इति उच्यताम्। अन्त्यं हल् इति किम्? अन्त्यं तर्हि अन्त्यम् अक्षरं हल् इत्यनेन यः वर्णः बोध्यते सः वर्णः अक्षरम् इत्यपि वक्तुं शक्यते। तस्मात् अन्त्यम् अक्षरम्, अन्त्ये भवम् अन्त्यम्, अन्त्यम् अक्षरम्, अन्तिमः हल् वर्णः। अर्थात् यदि उपदेशे, अधुना किम् अत्र कर्तव्यमस्ति? उपरिष्टात् सूत्रात्, उपरि यत् सूत्रमस्ति तस्मात् सूत्रात् इदमेकं पदम् अनुवर्तनीयम्। किं तदिति चेत् उपदेशे इति पदम् अनुवर्तनीयम्। तद् आगतम् उपदेशे। उपदेशे अन्त्यं हल्, क्वचित् उपदेशः वर्तते, तत्र यदि अन्ते हल् स्यात् तर्हि तस्य उपदेशः अस्ति। तत्र यदि अन्ते हल् अस्ति तर्हि तस्य किं कर्तव्यम्? इत् संज्ञा कर्तव्या इति अत्र बोद्धव्यम्। तस्य इत् संज्ञा कर्तव्या। तस्मात् उपरितनात् सूत्रात् इत् इति पदम् अनुवर्तते। तर्हि अधुना कः अर्थः भवति इति चेत् उपदेशे अन्त्यं हल् इत् भवति, अर्थात् उपदेशे विद्यमानः अन्तिमः हल् वर्णः इत् संज्ञकः भवति, तस्य इत् इति संज्ञा भवति इति अर्थः लभ्यते। परन्तु पाणिनिना केवलं हलन्त्यम् इति लिखितम्। उपरितनसूत्रात् उपदेशे जनुनासिक इति सूत्रात् उपदेशे इति अनुवर्तते इति एवं रूपेण अस्य अर्थः सम्पन्नः। तर्हि अत्र अनुवृत्तिः वर्तते। कस्य अनुवृत्तिः कस्य न भवति? यथा अच् इति पदमस्ति, अनुनासिकः अच् इति अत्र इति अत्र इदमस्ति अच् इति पदं, तादृशं सजातीयं पदम् अत्र हल् इति वर्तते। अनुनासिक इत्यस्य अनुवृत्तिः नास्ति, अन्त्यं हल् इत्येव। यतोहि हल् हल् अनुनासिक इत्यस्य अनुवर्तनं कर्तव्यं नास्ति, अन्त्यः हल् भवति चेत् पर्याप्तम्। इत्यस्य तत् सजातीयं पदम् अत्र नास्ति, तस्मात् तद् अनुवर्तते। उपदेशे इत्यस्य सजातीयं पदं नास्ति, तदपि अनुवर्तते। इत्येवं रूपेण अत्र अनुवृत्तिः जाता। एवञ्च सूत्रस्य अर्थः सम्पन्नः। उपदेशे अन्त्यः हल् भवति चेत् तस्य इत् संज्ञा भवति इति सरलम्। तर्हि क्वचित् अस्य उपयोगः। उदाहरणस्थलं किम्? तर्हि अस्य उदाहरणस्थलं यथा किमपि एकं सूत्रं, यथा इदमेव यदि सूत्रं स्वीकुर्मः, अथवा ऊण् इति सूत्रमेव वर्तते। अस्मिन् सूत्रे अस्य सूत्रस्य अन्ते हल् वर्तते। अस्य सूत्रस्य अन्ते हल् वर्तते, ऐवुण्। अन्त्यं हल् इदम्, अस्य णकारस्य इत् संज्ञा भवति। अयम् उपदेशः एव वर्तते। धातुसूत्रगणोणादि वाक्यलिङ्गानुशासन इदं सूत्रमस्ति। तर्हि अत्र विद्यमानः यः णकारः सः अन्त्यः हल् वर्तते। सूत्रे उपदेशे, सूत्रे केवलं सूत्रे न, उपदेशे यदि हल् अन्त्यः अस्ति, अन्त्यः हल् अस्ति तर्हि तस्य इत् संज्ञा भवति। तत्र नकारस्य इत् संज्ञा। एवं रूपेण माहेश्वरसूत्रेषु सर्वत्र अन्त्यः वर्णः हल् वर्णः वर्तते, व्यञ्जनमस्ति। तर्हि तत्र तस्मात् तत्र वाक्यम् आगतम् येषाम् अन्त्या इतः
इति माहेश्वराणि सूत्राणि एतानि माहेश्वरसूत्राणि येषाम् अन्त्याः एतेषां सूत्राणाम् अन्ते भवाः ये हल् वर्णाः तेषाम् इत्संज्ञा इति एवं रूपेण तत्र अर्थः भवति। तर्हि उपदेशे हलन्तम् इति सूत्रस्य अर्थः अधुना सम्पन्नः। एतावत्पर्यन्तं सन्देहादिकम् अस्ति चेत् प्रष्टुं शक्यते। तत्र हल् हल् इत्यस्य अर्थद्वयं भवितुं शक्नोति न? हल् इत्यस्य अर्थद्वयं भवति, तस्मात् अत्र व्याख्यानबलात् हल् इत्यनेन व्यञ्जनानि ग्राह्यानि, न केवलम् अन्तिमं हल् इति सूत्रम्। एवम्। अग्रे अधुना सूत्रद्वयम् अत्र गतम्। उपदेशे अनुनासिकः अच्। प्रथमसूत्रेण अचाम् इति संज्ञा कृता। ये अनुनासिकाः अचः भवन्ति तेषाम् अचाम् इति संज्ञा कृता। द्वितीयसूत्रेण हलाम् इति संज्ञा कृता। परन्तु न सर्वेषां हलाम्। यदि हल् अन्ते वर्तते तर्हि तस्य, अच् यदि अनुनासिकः अस्ति तस्य, न सर्वेषाम् अचाम् तथा संज्ञा भवति। अग्रिमं सूत्रमस्ति न विभक्तौ तुस्माः इति इदं सूत्रं वर्तते। न विभक्तौ तुस्माः। अधुना उपरितनसूत्रद्वयेन अचां हलाञ्च इति संज्ञा कृता, परन्तु तेन किमपि अनिष्टम् आपद्यते। किं तत् अनिष्टम् इति चेत् तत्र विभक्तिः इति किमपि अस्ति। विभक्तिः इति आवश्यकं। गच्छतु अधः। विभक्तिः सु औ जस् अम् औ चस् क्षाभ्यां भिस् इति एवं रूपेण एकविंशतिः प्रत्ययाः सन्ति। तेषां नाम विभक्तिः इति वर्तते। ततः परं तिप् तस् जी सिप् थस् थ इति एवं रूपेण अष्टादश प्रत्ययाः सन्ति। तेषामपि विभक्तिः नाम वर्तते। तत्र एकं सूत्रमस्ति विभक्तिश्च इत्यनेन द्वयोरपि विभक्तिसंज्ञा भवति, न केवलम् एकस्य। तर्हि अत्र एताः विभक्तयः सन्ति। प्रत्येकं प्रत्ययः प्रत्ययाः विभक्तिसंज्ञकाः भवन्ति। अत्र विभक्तौ यदि क्वचित् तकारः सकारः मकारः, अत्र तु इति लिखितमस्ति। तु इत्यनेन किं बोद्धव्यं? तु इत्यस्य अर्थः भवति तवर्गः। न केवलम् अत्र त तकारः, तर्हि तवर्गः। तर्हि तवर्ग सकार मकार सकारः मकारः इति एते अत्र बोद्धव्याः। तवर्ग सकारः मकारः तद्भवति तुस् तुस्माः इति। तुस्माः इति किम् इति चेत् तवर्गः सकारः मकारः समासः क्रियते चेत् तुस्माः। यदि विभक्तौ तवर्ग सकार मकाराणाम् इत्संज्ञा प्राप्नोति हलन्त्यम् इति सूत्रेण, यतोहि तवर्ग सकार मकाराः सर्वेपि सर्वाणि व्यञ्जनानि, तर्हि केन इत्संज्ञा प्राप्ता? तर्हि हलन्त्यम् इति सूत्रेण प्राप्ता। हलन्त्यम् इति सूत्रेण विभक्तौ तवर्ग सकार मकाराणां यदि इत्संज्ञा प्राप्ता तर्हि सा न भवति इति वारणं कृतं, निषेधः कृतः। निषेधसूत्रमिदं संज्ञानिषेधः वर्तते। अत्र एवं संज्ञा न कर्तव्या। विभक्तौ यदि क्वचित् एवं संज्ञा प्राप्ता चेत् तर्हि अत्र विभक्तयः सन्ति। अत्र अत्र इदं यत् प्रथमं सूत्रमस्ति तद्वस्तुतः सु इति वर्तते। भवतु तत् सु इत्यत्र ऊकारः वर्तते, सः अनुनासिका अस्ति। तस्य अजन् उपदेशे जनुनासिक इत्यनेन इत्संज्ञा भवति। परन्तु तत् गतम्। अधुना अत्र सु औजस् जस् इति एका एका विभक्तिः।
अस्यां विभक्तौ अन्तिमः वर्णः सकारः। हलन्त्यम् उपदेशे अन्त्यः हल् अस्ति, तस्मात् अस्य इत्संज्ञा हलन्त्यम् इति सूत्रेण प्राप्ता। इदमेकमत्र बोद्धव्यम्, यदा यदा व्याकरणे इदं कार्यं प्राप्तम्, इदं संज्ञा प्राप्ता इति उच्यते, तस्य अर्थः अभिप्रायः एवं भवति, केनचित् सूत्रेण इदम् अधुना प्राप्तम् अस्ति परन्तु न भविष्यति। प्राप्त शब्द से प्रयोग व्याकरणे सामान्यतः अस्मिन् अर्थे क्रियते। यत् संज्ञा प्राप्ता, तर्हि प्राप्ता इति पदम् आगतं चेत् इदं बोद्धव्यं, तर्हि अग्रे किञ्चित् तन्न भविष्यति, अन्यथा किमपि अस्ति, तदा एव अत्र प्राप्त शब्दस्य प्रयोगः क्रियते। तर्हि अनेन सूत्रेण अत्र इत्संज्ञा प्राप्ता, हलन्तम् इति सूत्रेण अत्र सकारस्य इत्संज्ञा प्राप्ता। तस्मात् परन्तु तद् अनिष्टमस्ति, पाणिनिः न इच्छति अत्र सकारस्य इत्संज्ञा भवतु, परन्तु साधारणं सूत्रं कृतं हलन्त्यं, तस्मात् सा प्राप्ता, तर्हि वारणं कर्तव्यम्, अन्यथा अनिष्टापत्तिः। तर्हि किं कर्तव्यं, वारणार्थं सूत्रमेव लिखितं। विभक्तौ यदि तवर्गस्थवर्णाः त, थ, द, ध, न एते, एवञ्च सकारः अथवा मकारः, अत्र सकारः अस्ति, तर्हि अयं विभक्तौ विद्यमानः सकारः यस्य इत्संज्ञा प्राप्ता तस्य इत्संज्ञा न भवति इति सूत्रस्य अर्थः। तर्हि विभक्तौ उपदेशे एव तत् अस्ति, तर्हि उपदेशे इति अनुवर्तते। विभक्तौ तवर्ग समाः, तवर्ग सकार मकाराः एते हल् वर्णाः एव सन्ति, तस्मात् हल् तेषाम् इत्संज्ञा न भवति। तर्हि अत्र वस्तुतः किं कर्तव्यं स्यात्, तुस्माः हल् इत्यस्य परिवर्तनं किञ्चित् कर्तव्यं स्यात्। हलः, तुस्माः इति बहुवचनं वर्तते, तस्मात् एते एते हल् वर्णाः, हलः, हल् हलौ हलः इति बहुवचनं भवति। हलः तुस्माः, अत्रापि संज्ञायां न इतः इत्यपि बहुवचनं कर्तव्यं स्यात्। तुस्माः न इतः इति एवम् अत्र अर्थः भवति। अग्रे एतावदवगतं मन्ये। तर्हि अयं विभक्तिपरिणामः एवं क्रियते। अग्रे सूत्रमस्ति आदिर् ङेटुडवः। अत्र पाणिनिना क्वचित् क्वचित् किं कृतमस्ति, सामान्यतः धातुपाठे आधिक्येन अस्ति, धातोः पूर्वं ङि टु डु इति एवं वर्णाः लिखिताः सन्ति। यथा डु, डुक्रै, करणे, डुक्रै इति धातुः उल्लिखितः वर्तते। अत्र आदौ डु इति अस्ति, टु नदी समृद्धौ इति एकम् अस्ति, टु नदी समृद्धौ इति टु नदी इति अस्ति, तर्हि अत्र टु इति वर्तते। एवं रूपेण अत्र डु टु अथवा ङि इति एते शब्दाः अथवा वर्णसमुदायः, अत्र एकः वर्णः नास्ति, डु इति समुदायः वर्तते, टु इति समुदायः वर्तते, ङि इति समुदायः वर्तते। यदि आदिः स्यात्, क्वचित् आदिः ङि वर्तते, डु वर्तते, टु वर्तते, तर्हि तेषाम् अत्र इ टु डु एतेषां बहुवचनं भवति, यथा साधुः, साधुः, साधवः, तद्वदत्र इ टु डु अस्य बहुवचनं कुर्मः चेत् इ टु डवः। एतेषाम् आदिः आदिर् इ टु डवः, आदिः यदि इ टु डु अस्ति तर्हि तस्य इत् संज्ञा भवति, तस्मादत्र इत् संज्ञा भवति, तर्हि इत् इति अनुवर्तते। तत्रापि इतः ईटुडवः इतः इति कर्तव्यं, विभक्ति विपरिणामः कर्तव्यः स्यात्। तर्हि आदयः इति आवश्यकमस्ति, परन्तु तथा न कृतं। परन्तु किं कुत्र इदम्, उपदेशे, तर्हि उपदेशे यः आदिः इकार इ टु डु, इः टुः डुः, तर्हि तस्य इत् संज्ञा भवति, अथवा आदयः आदौ विद्यमानाः ईटुडवः इत्संज्ञकाः भवन्ति इति अर्थः आयाति। अग्रे एकं सूत्रमस्ति, इदं गतम्, अग्रिमं सूत्रं शः प्रत्ययस्य, प्रत्ययस्य शः तस्य किं भवति, इत् संज्ञा भवति, प्रत्ययस्य शकारस्य इत् संज्ञा भवति, इत् इति अनुवर्तते। उपदेशे प्रत्ययः उपदेशाय एव अस्ति, तस्मात् उपदेशे
उपदेशस्थले प्रत्ययः यत्र कुत्रापि प्रत्ययः दृष्टः चेत् तन्न कर्तव्यम्। उपदेशे यदा पाणिनिः प्रत्ययम् उल्लिखति तत्स्थले यदि तस्य तत्प्रत्ययस्य आदिः इति अनुवर्तनीयमस्ति, तत्प्रत्ययस्य आदिवर्णः शकारः अस्ति, तदा एव इत्संज्ञा भवति। अन्यथा अग्रे क्वचित् प्रक्रिया भवति, तदा अपि सकारस्य शकारः भवति। यथा पठिष्यति इति अस्ति, तस्य परिणामः भवति पठिष्यति इति। अत्र अत्र का समस्या उत्पद्येत तर्हि वस्तुतः स्य इति प्रत्ययः वर्तते, अत्र तस्य परिणामः जातः शकारत्वेन, तर्हि प्रत्ययस्य आदिः शकारः अस्ति, तत्रापि संज्ञा प्राप्नोति तन्न। तस्मात् किं कुत्र कर्तव्यं तत् उपदेशे, अर्थात् यत्र पाणिनिना प्रत्ययः उल्लिखितः अस्ति तत्र यदि शकारः अस्ति आदिः अस्ति तर्हि तस्य इत्संज्ञा भवति। तस्मात् प्रत्ययस्य आदिः शकारः उपदेशे इत्संज्ञकः भवति इति अस्य सूत्रस्य अर्थः भवति। अत्र तस्य उदाहरणानि तत्र तत्र सन्ति। अग्रे अग्रिमं सूत्रमस्ति चुटु। चुटु किम् इदं चुटु भोः? तर्हि चुटु इति चु इति टु इति च वर्तते, चुश्च टुश्च, तर्हि शब्दद्वयमस्ति चु च वर्गः ट वर्गः, तर्हि तयोः मेलनं कृतं द्वन्द्वसमासः कृतः, तर्हि द्विवचनं भविष्यति। तेन चु चुटु, यथा साधुः साधु चुटु, अत्र चुटु नास्ति, चुटु इति अस्ति। टु दीर्घः वर्तते, चु ह्रस्वः वर्तते, तर्हि चकार च वर्ग ट वर्गौ इति, च वर्गः ट वर्गश्च, तर्हि च वर्ग ट वर्गयोः किं भवति? इत्संज्ञा भवति। परन्तु सर्वेषां यत्र कुत्रापि च वर्गः ट वर्गः तदा भवति वा? तन्न। तर्हि किम् अस्ति अत्र? प्रत्ययस्य चुटु उपदेशे उपदेशस्थाने, तत्र यत्र उपदेशः कृतः तदानीमेव, तर्हि प्रत्यये यत्र कुत्रापि चकार च वर्गः ट वर्गः अस्ति चेत् भवति वा? तदपि न। यदि सः आदिः वर्तते, प्रत्ययस्य आदिः च वर्गः ट वर्गः अस्ति चेत् तस्य इत्संज्ञा भवति। एवं रूपेण अनुवृत्तिः अत्र प्रवर्तते। तर्हि चुटु इतौ इति कर्तव्यं स्यात्, केवलम् इत् इति न। यदि तत्रत्यमेव ग्राह्यं तर्हि चुटु इति द्विवचनमस्ति, तस्मात् संज्ञायाः अपि द्विवचनं। चुटु इतौ स्तः, तर्हि अत्र आदिः आदि प्रत्ययस्य आदि चुटु इतौ स्तः उपदेशस्थले इति अर्थः अत्र लभ्यते। चुटु च वर्ग ट वर्गः, अत्र सु औजस्, अत्र जस् इति अत्र एकः प्रत्ययः वर्तते, जस्। अत्र जकारः ट वर्गीयः वर्तते, च छ ज झ, तर्हि अस्य जकारस्य अनेन सूत्रेण चुटु इति सूत्रेण इत्संज्ञा भवति। प्राप् न प्राप् भवति। वारणं कस्य कृतमस्ति? सकारस्य। अन्त्यः हलन्त्यम् इत्येन प्राप्तस्य वारणं कृतम्। न विभक्तौ तुस्मः इति कस्य वारणं करोति? हलन्त्यम् इत्येन न प्राप्तस्य प्राप्तायाः संज्ञायाः वारणं करोति। परन्तु तेनापि अनिष्टापत्तिः क्वचित् क्वचित् तु कर्तव्यमस्ति। तस्मात् अत्र तु अयं प्रत्ययस्य आदिः वर्तते, तत्तु अन्त्यस्य विषये आसीत्, इदं प्रत्ययस्य आदि विषये वर्तते। तस्मात् प्रत्ययस्य आदिः च वर्गः ट वर्गः अस्ति चेत् इत्संज्ञकः भवति। तत् विभक्तौ अपि तथा भवति, अन्यथा तु अस्य जकारस्य इत्संज्ञा यदि न भवेत् तर्हि तु तिष्ठेत्, तद् अनुचितम्। एवं रूपेण अत्र बोद्धव्यम्। अयं ट वर्ग, अत्र टा इति अस्ति किल, अयमपि प्रत्ययः विभक्तिप्रत्ययः, टकारस्य इत्संज्ञा भवति, यतोहि चुटु इति अत्र सूत्रं वर्तते। अग्रे लशकु लशक्व तद्धिते, लशकु अतद्धिते इति अस्ति, लशकु अतद्धिते। अत्र सप्तमी वर्तते, तस्मात् मया अत्र आनीय स्थापितम्। लशकु किमिदं लशकु? ल लकारः, शकारः, कु इत्यनेन क वर्गः इति एते बोद्धव्याः। लशक लशकु लशक् लशकु अतद्धिते संधौ कृते
लशक्व तद्धिते इति सूत्रं जातम्। तत्र किं किम् आनेयम् अस्ति उपरिष्टात् प्रत्ययस्य आदिः उपदेशे इति सर्वम् अत्र आयाति। अत्र इत् संज्ञा भवति। तर्हि लशकु इति पाणिनिना एकवचनमेव कृतं, तस्मात् अत्रापि एकवचनं भवतु, चिन्ता नास्ति। न अन्यथा लशकवः इति बहुवचनं स्यात् खलु, तथा तथा तु न कृतं। यदि क्वचित् अतद्धिते इत्युक्ते तद्धित प्रत्ययाः केचित् भवन्ति। तद्धित प्रत्ययाः ये भवन्ति तान् प्रत्ययान् विहाय अन्यत्र यत्र कुत्रापि प्रत्ययः वर्तते तस्य यः आदिवर्णः सः यदि लकारः शकारः कवर्गः वा अस्ति तर्हि तस्य इत्संज्ञा भवति लशकु अतद्धिते। उपदेशस्थले तद्धित प्रत्ययान् विहाय अन्यत्र अन्ये ये प्रत्ययाः सन्ति तत्र तस्य प्रत्ययस्य आदिः लकारः शकारः कवर्गः वा भवति चेत् इत्संज्ञकः भवति इत्यस्य अर्थः। अधुना अत्र इत् इति आगतमस्ति। तस्य अत्र किं कर्तव्यमस्ति, इत् इत्यस्य यदि षष्ठी विभक्ति भवति तर्हि किं भवेत्, इत् इतौ इतः मरुतः, षष्ठ्यां मरुतः भवति तद्वत् इतः इतः तस्य इतः अयं यः इत् यस्य इत् संज्ञा भवति तस्य इतः किं कर्तव्यं भोः, तर्हि तस्य इतः लोपः कर्तव्यः। लोपः कः इति विषये अग्रे आलोचना वर्तते, तदर्थं सूत्रमस्ति। परन्तु अधुना एतावता किं बोद्धव्यं यत् येषाम् इत् संज्ञा जाता तस्य इतः, यस्य इत् संज्ञा जाता तस्य इतः, अत्र इतः इति षष्ठ्येकवचनं वर्तते, तस्य इतः सः यः इत् तस्य किं कर्तव्यं, लोपः कर्तव्यः। लोपः इति अपि किमस्ति इति अग्रे स्पष्टं भवेत्। तर्हि अद्यतनः पाठः अत्रैव विरामं गन्तुं शक्नोति, यतोहि समयावधिः मुद्रणसमयावधिः पर्याप्तो नास्ति।